डमट्टमट्टमट्टमन्निनादवट्टमर्मरचकार ताण्डवं तनोतु नः शिव शिवम्। जटाकटाः सम्भ्रम भ्रमन्निलिम्प निर्झरी विलोलवीचि वल्लरी विराजमान मूर्धनि। दगद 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 ज्वलल्ललाट पट्ट पावके किशोर चन्द्रशेखरे रतप्रदीक्षणं मम। धराधरेन्द्र नन्दिनी विलास बन्धु बन्धुर स्फुरद्दिगन्त सन्तति प्रमोदमान मानसे। कृपाकटाक्ष धोरणि निरुद्ध दुर्धरापदि क्वचित् दिगम्बरे मनो विनोद मे तु वस्तुनि। जटाभुजङ्ग पिङ्गल स्फुरत् फणामणि प्रभा कदम्ब कुङ्कुम द्रव प्रलिप्त दिग्वधू मुखे। मदान्त सिन्दूर स्फुरत् गुत्तरीय मेदुरे मनो विनोदमद्भुतं बिभर्तु भूत भर्तरी। सहस्रलोचन प्रभृति शेषलेख शेखर प्रसून धूलि धोरणि विदुसराङ्घ्रिपीठभू। भुजङ्गराजमालया निबद्ध जाट जूटक श्रिये चिराय जायतां चकोर बन्धुशेखर। ललाट चत्वर ज्वल धनञ्जय स्फुलिङ्ग बाणि पीत पञ्चसायकं नमन्निलिम्प नायकम्। सुधामयूखलेखया विराजमान शेखरं महाकपाल सम्पदे शिरोजटालमस्तु नः। कराल बाल पट्टिकाल धनञ्जयाहुतीकृत प्रचण्ड पञ्चसायके। धराधरेन्द्र नन्दिनी कुचाग्र चित्रपत्रक प्रकल्पनैक शिल्पिनी त्रिलोचने रतिर्मम। नवीन मेघ मण्डले निरुद्ध दुर्धर स्फुरत् कुहो निषेधिनी तम प्रबन्ध बद्ध कन्दरा। निलिम्प निर्झरी धरस्तनोतु कृत्ति सिन्धुर कला निदान बन्धुर श्रियं जगद्दुरन्धर। प्रफुल्ल नील पङ्कज प्रपञ्च कालिम प्रभावलम्बि कण्ठ कन्दली रुचि प्रबद्ध कन्दरम्। स्मरच्छिदं पुरच्छिदं भवच्छिदं मखच्छिदं गजच्छिदान्धकच्छिदं तमन्तकच्छिदं भजे। अखर्व सर्व मङ्गला कला कदम्ब मञ्जरी रस प्रवाह माधुरी विजृम्भणा मधुव्रतम्। स्मरान्तकं पुरान्तकं भवान्तकं मखान्तकं गजान्तकान्तकान्तकं तमन्तकान्तकं भजे। जयत्वदप्रविभ्रम विनिर्गमत्क्रमस्फुरत्करालभालहव्यवाट्। धिमिद्धिमिद्धिमिध्वनन् मृदङ्ग तुङ्ग मङ्गल ध्वनिक्रम प्रवर्तित प्रचण्ड ताण्डव शिव। दृशद्विचित्रतल्पयोर्भुजङ्ग मौक्तिकसृजोर्गरिष्ठ रत्नलोष्टयो सुहृद्विपक्ष पक्षयो। तृणारविन्द चक्षुषो प्रजामही महेन्द्रयो सम्प्रवृत्तिकः कदा सदा शिवं भजाम्यहम्।